नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोफलजललवैरर्घ्यरचना स्वकीयैरम्भोभिस्सलिलनिधिसौहित्यरचना त्वदीयाभिर्पाद्भिस्तव जननि वाचां स्तुतिर्यम्। उपमञ्चं विराजमानान् विदुषः मानधनान् अध्यापकान् प्रणम्य अन्यांश्च संस्कृतानुरागिणः सभ्यान् सर्वान् यथायोग्यं सत्करोमि। महता समारोहेण प्रचलतः संस्कृतसप्ताहस्य अद्य तृतीयदिवसीय कार्यक्रमः। कार्यक्रमस्य अस्य वेदोद्घोषेण शुभारम्भणाय संस्कृतविभागीय शोधच्छात्रान् वासुदेवादीन् आह्वयामि। अथ शुक्लयजुर्वेदीयं शिवसङ्कल्पसूक्तम्। अस्य सूक्तस्य याज्ञवल्क्य ऋषिः अनुष्टुवादीनि छन्दांसि मनोदेवता ब्रह्मयज्ञजपे विनियोगः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजा निगर्भधम त्वमजा सिगर्भधम्मा गायत्री त्रिष्टुब्जागत्यानुष्टुप् पंक्त्या सह मृहत्युष्णीः काकुप्सूचिभिः शम्यन्तु त्वा द्विपदाजाश्चतुःपदा स्त्रीपदाजाश्च खट्पदाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः शम्यन्तु त्वा सहस्तोमाः सह छन्दस आवृताः सह प्रमा रेखायाः सप्तदैव्याः पूर्वेखां पन्था मानुदृश्याधीरा अन्वाले भीरे रथियो न रश्मीन् जज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिखान् ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु जेन कर्माण्यपसो मणिकिनो जये कृण्वन्ति विदथे क्षुधीराः जदपूर्वं जक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु जप्रज्ञानमुतचेतो धृतिश्च जज्योतिरन्तरमृतं प्रजासु जस्मान्नरेते किञ्चन कर्म क्रियते तन्मे मनः
शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भाविक्षः परिग्रहि तममृतेन सर्वं येन जज्ञस्तायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः यस्मिंश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारथिरश्व निवजन्मनुख्याने नीयते विषुविर्बाजिन एव हृत्प्रतिष्ठन् जादजिरन् जाविष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु। सुमधुरस्वरेण सस्वरं वङ्गदेशे प्रसिद्धां माध्यन्दिनशाखाम् अनुसृत्य शुक्लयजुर्वेदीय शिवसङ्कल्पसूक्तं पठितवद्भ्यः अग्रजेभ्यः धन्यवादाः। संस्कृतसप्ताहस्य अनुष्ठानमिदं संस्कृतभाषायाः भारतीयसंस्कृतेश्च प्रचाराय प्रसाराय एव। प्रचारप्रसारौ च विजातीयेषु एव विधेयौ, न हि सजातीयेषु अस्मासु विहिताभ्यां प्रचारप्रसाराभ्यां किमपि सिद्ध्यति। बहिः प्रचारप्रसाराभ्यां कदाचित् ग्रामं ग्रामं गच्छामः, संस्कृतशिक्षां यच्छामः इति मार्गः अवलम्ब्यः, अथवा कदाचित् चित्रमुद्रणं वीडियो कृत्वा सोशल मीडिया मध्ये प्रकाशनीयम्। हास्यकौतुकानि मीम्स् अपि उत्तमसाधनानि भवन्ति। हास्यं कः नेच्छति? हास्यरसस्य आस्वादनेन अभिमानस्य शैथिल्यं जायते इति साहित्यिकाः कथयन्ति। तमिमं हास्यरसं हास्यसाहित्यं च अवगमयतु अस्मान् इति डॉक्टर गोपीकृष्ण रेगुमहोदयाः प्रार्थ्यन्ते। हे हेरम्ब किमम्ब रोदिषि कुतः कर्णोलुठत्यग्निभूः किं ते स्कन्दविचेष्टितं मम पुरः सङ्ख्याकृता चक्षुषा नैतत्यप्युचितं गजास्य चरितं नासामिमीतैम्ब मे तावेवं सहसा विलोक्य हसित व्यग्रा शिवा पातु वः। अत्र अस्मिन् मञ्चे अद्य हास्यस्य विषये किञ्चित् वक्तव्यम् इति मयि आपतितम्। सामान्यतया कालेऽस्मिन् हास्यस्य महान् प्रचारः दृश्यते। यदि वयम् अवलोकयामः चलचित्रादिषु वा भवतु सर्वत्रैव इदानीम् अस्माकं सञ्चालकेन यथा दर्शितं मीम्स् इत्यादिद्वारा सोशल् मीडिया मध्ये चलचित्रादिषु अपि कपिल शर्मा शो इत्यादि द्वारा हास्यस्य बहु प्राधान्यं बहुधा प्रचारः वर्तते। अतः तद्विषये अस्माकं प्राचीनानां का अवधारणा, तैः कथं तत् साधितमासीत्, तस्मिन् काले कीदृश कपिल शर्मा शो आसीत् इत्यादि विषये किञ्चित् परिचयार्थं
यथाशक्ति प्रयासः क्रियते। हास्यरसः यदा रसत्वेन वयं पश्यामः, नवरसेषु अन्यतमं वर्तते। तस्य च शृङ्गाररसेन सह सम्बन्धः उच्यते। शृङ्गाराधि भवेद् हास्यः इति। तस्य मूलस्थानं शृङ्गारः इत्युच्यते। शृङ्गारात् हास्यस्य उत्पत्तिः। एवं शृङ्गारस्य अङ्गरसरूपेण नाट्यशास्त्रे हास्यरसः प्रसिद्धः। इदं तु नाट्यशास्त्रीयपरिभाषा। तत्र पुनः हास्यस्य द्वैविध्यमुच्यते आत्मस्थपरस्थाभ्याम्। आत्मस्थः नाम स्वयं यदा हसति, स्वविषयमालोक्य स्वयं स्वस्मिन् यदा हसति तत् आत्मस्थ इत्युच्यते। परविषयमालोक्य यदा हसति तत् परस्थ इत्युच्यते। तत्र आत्मस्थस्य उदाहरणं तत्र ददति शिवस्य विषये। पाणौ कङ्कणमुत्फण फणिपतिः, नेत्रं ज्वलत् पावकं, कण्ठ कुण्ठितकालकूटकुटिलः, वस्त्रं गजेन्द्राजिनं, गौरीलोचनलोभनाय सुभगो वेषो वरस्यैष मे, गण्डोल्लासि विभावितः पशुपतिर्हास्योद्गमः पातु वः। शिवः विवाहार्थं गच्छति। तत्र स्वस्य वेषम् अवलोक्य वरस्य कीदृशोऽयं वेषः इति चिन्तयति इति। किमस्ति? आभूषणं यदस्ति, नागः वर्तते, सर्पः अस्ति। सर्पं दृष्ट्वा सर्वे पलायन्ते। पुनः ललाटे तिलकस्य स्थाने तु अग्निः वर्तते। तृतीया च नेत्रं तस्य तदग्निः अस्ति। कण्ठे मालायाः स्थाने कण्ठे तु विषं वर्तते, कालकूटविषम् अस्ति। पुनः वस्त्रं किमस्ति? गजेन्द्राननं, चर्माम्बरः सः अस्ति, चर्मणः वस्त्रम् अस्ति। एतादृशवेषेण वररूपेण अहं गच्छामि इति कृत्वा शिवः स्वयं हसति। स्वस्यैव वेषं विलोक्य सः स्वयं हसति इति अत्र उक्तमस्ति। इदं भवति आत्मस्थहास्यं, स्वयमेव स्वविषये। वयमपि कुर्मः यदा कदाचित्, विशिष्य अस्माकं बाल्यकालस्य चित्रादिकं वयं पश्यामः अथवा तादृशं घटनां स्मरामश्चेत्, ओ मया तदा एवं कृतम् इति अस्माकं स्वयं हासः भवति। परस्थः इति यदा उच्यते तद्भवति अपरस्य विषये। तत्र बहु इत्थमस्ति। तत्र वेशभूषादिविषयेण वा भवतु, भाषादिविषयेण वा भवतु, तत्सर्वं परस्थहास्यम् इत्युच्यते। नाटके सामान्यतया परस्थहास्यस्य प्रकाशः भवति। अन्यस्य विषये वेषवैकृतादिना वैचित्र्यं सम्पाद्य हासः उत्पाद्यते। एवं द्विविधः हासः इति नाट्यशास्त्रादिदिशा वयं पश्यामश्चेदस्ति। इदानीं यदि वयं रसविषयतया अवलोकयामश्चेत्, अनुभवदृष्ट्या अवलोकयामश्चेत्, अन्येभ्यः रसेभ्यः हास्यरसस्य एकम् अत्यन्तं विशिष्टं वैशिष्ट्यं वर्तते। अवश्यं हास्यरसः अस्माकं मनः प्रफुल्लयति, उल्लासयति, तत्सर्वं तु अस्ति एव, तत् अन्येष्वपि भवति। किन्तु यदा रसास्वादः भवति तस्मिन् काले अन्येषु रसेषु, करुणादिषु, शृङ्गारं वा भवतु, करुणा वा भवतु, अन्यः कोऽपि वा भवतु, सर्वत्र रसेषु तेन सह यः नटः अथवा यदाधारतया अस्माभिः रसः आस्वाद्यते
तदाधारतया एव तेन सह अस्माकं तादात्म्यम् अपेक्षते। सोऽयम् इति यदा भावः भवति अहं तत्स्थाने स्थित्वा तदीय भावं यदा अनुभवामि तदा एव अस्माकं रसास्वादः भवति। यः नटः अस्ति वीररसप्रधाने सः वैरं यदा दर्शयति, यदा भीमसेनः स्ववीरसतां दर्शयति, युद्धं करोति, अहमपि तादृशोऽस्मि इति यदा भावः भवति अस्मासुपि वीररसः उत्पद्यते। यदा रामः रोदिति सीतायाः विरहात् रामोऽहमिति मत्वा यदा अस्माभिरपि तस्य कारुण्यं यदनुभूयते, शोकः, तदा अस्मासु तादृशरसोत्पत्तिः भवति। किन्तु हास्यरसे कदापि एवं न सम्भवति। यद्विषयकः हास्यं भवति, स्वस्य वा भवतु परस्य वा भवतु, तद्विषये तादात्म्ये आपन्ने हास्यं न उत्पद्यते। सर्वदैव परस्थेन भूत्वा एव हास्यस्य आस्वादः करणीयः। अन्येषु रसेषु इदं वैशिष्ट्यं नास्ति। हास्यरसः भवता आस्वादनीयश्चेत् अवश्यमेव भवान् परः स्यात्। स्वस्मादपि स्वयं परत्वं सम्पाद्यैव भवान् हसितुं शक्नोति। यस्मिन् काले एतादृशं जायते तस्मिन् काले भवतां हासः न भवति। अन्ये सर्वे हसन्ति चेत् भवतां किं भवति? यस्मिन् काले भवदुपरि अन्ये हसनं कुर्वन्ति, भवतः हासः आगच्छति वा? अत एव आङ्ग्लभाषायाम् उच्यते कामेडी यदस्ति तेषां परिभाषा इदं भवति, यः चिन्तयति तद्विषये हास्यं भवति। जीवनं यः चिन्तयति तद्विषयक हास्यं भवति, यः अनुभवति तद्विषये तु हास्यं न भवति। तद्विषये तत्तु शोकः स्यात्। यस्याम् अवस्थायां भवान् अस्ति, भवान् तस्याम् अवस्थायां स्थित्वा यदा पश्यति अन्ये हसन्ति चेत् अवश्यं भवतः हासः न आगमिष्यति। एवं खलु? इदं तु सर्वानुभववेद्यम् अस्ति। अतः हास्यरसस्य आस्वादनं भवता कर्तव्यम् इत्युक्तौ आदवेव तत् स्वस्मात् भिन्नं किञ्चित् इति अवश्यं भावयेत्। मम विषये अहं स्वयं हसितुं न पारयामि। यस्मिंश्च दिने भवान् तत् शक्नोति तस्मिंश्च दिने भवता वस्तुतः मुक्तिरेव जातः इति चिन्तनीयं। तादृशः तदा भवान् भवति। भवतः शान्ति अथवा भवता मनसः औन्नत्यं तद्दर्शयति। यः अत्यन्तम् उन्नतः मनसा परिपक्वः स एव स्वस्य विषये स्वयमेव हसितुं शक्नोति। अन्ये तथा कर्तुं न शक्नुवन्ति। इदमेव वैशिष्ट्यं हास्यस्य वर्तते। अत एव हास्यरसः, हास्यमिति शब्दोऽपि, हास्यरसरूपशब्दोऽपि हास्य इत्यतः एव, हास इत्यतः एव जातः अस्ति। अतः स्वस्मात् परत्वं यावत् न सम्पाद्यते तावत्पर्यन्तं भवन्तः वस्तुतः हसितुं न शक्नुवन्ति, हास्यम् आस्वादयितुं न शक्नुवन्ति। इदमेव हास्यस्य अन्यरसात् वैशिष्ट्यम्। अस्तु, इदानीम् अस्माभिः तस्य वैशिष्ट्यं किमिति दृष्टं। तर्हि तेन कः लाभः अस्ति? हास्यस्य उपयोगः किमर्थं करणीयः? सामान्यतया वयं कुत्र हास्यस्य उपयोगं कुर्मः? कदा वयं हास्यस्य उपयोगं कुर्मः? मनोरञ्जनार्थं मनसः यदा अस्माकं वैरस्यं जायते तदा वयम् अस्तु किञ्चित् हास्यं शृण्मः, हास्यं कुर्मः इति वयं प्रवृत्तिं कुर्मः। किन्तु केवलं मनोविनोदः एकः एव तस्य धर्मः नास्ति। हास्यरसस्य
मुख्यः धर्मः वर्तते वस्तुतः संशोधनं स्वस्य परस्य समाजस्य सर्वस्यापि संशोधनमेव हास्यरसस्य मुख्य उद्देश्यमस्ति। चिन्तयतु, भवन्तः वर्गेषु समये न उपस्थिताः भवन्ति, तथा खलु? सामान्यतया तु विलम्बेन तु आगच्छन्ति। तत्र इदानीं क्रोधे क्रियमाणे कश्चित् अध्यापकः यदि क्रोधं कृत्वा भवन्तं बहिष्करोति, तर्जयति, भत्सयति इत्यादि यदा क्रियते, भवतां मनसि का प्रतिक्रिया आगच्छति? भवतां मानसिकी प्रतिक्रिया कीदृशी स्यात्? क्रोधः स्यात्। क्रोधस्य विरुद्धतया क्रोधः एव आगच्छति। अस्तु, अहम् एतत् न करोमि। अस्तु, अयं यथा वदति सामान्यतया, अस्तु इदानीम् एवं तर्जयति खलु, तर्जयतु नाम अहमपि एवमेव करोमि इति शठः अस्मासु उत्पद्येत। तत्रैव यदि हास्यरूपेण तदुपस्थाप्येत, तदानीं किं भवति? आदौ अस्माकं क्लेशः यः अस्ति, नाम तद्विरुद्ध्य अयं माम् उपहसति इत्यादि वा तादृशं किञ्चित् यद्यद्वा भवतु, सः अंशः अपगतः भवति, न्यूनः भवति। परं च यदा भवान् किञ्चित् परं चिन्तयति, स्वतः स्वस्य दोषः कः अस्ति इति स्वयं भवतां बोधः भविष्यति। एवं संशोधनस्य अयम् एकः अत्यन्तम् उत्तमः उपायः अस्ति हास्यरसः। यद् हास्येन उक्तमस्ति तत् सर्वदा मनसि लग्नं भवति। क्रोधेन उक्तमपि लग्नं भवति, किन्तु प्रतिक्रिया तु भिन्ना भवति। हास्येन उक्तस्य प्रतिक्रिया भिन्ना एव भवति। तत् सर्वदा अस्मान् यदि अस्मद्विषयकं स्यात् चेत् लज्जां जनयति, अस्मासु लज्जाम् उत्पादयति। लज्जावशात् किं कुर्मः? तस्य परिष्कारार्थं वयं प्रयत्नं कुर्मः। इदम् अत्यन्तं मुख्यमस्ति हास्यस्य धर्मः। अतः भवन्तः यदि पश्यन्तु, यावद्वा हास्यात्मकविषयाणि वर्तन्ते तत् एतादृशं स्यात्। उदाहरणार्थं सामान्यतया वैद्यानां विषये तु सर्वेषाम् आक्षेपः भवत्येव खलु। तर्हि अस्माकमपि पूर्वजानां तथा आसीत्। तत्र वैद्यविषये तैः उच्यते, वैद्यराज नमस्तुभ्यं यमराज सहोदर, यमस्तु हरते प्राणान्, वैद्यः प्राणान् धनानि च। तस्य नमस्कारः क्रियते। भोः, भवान् तु यमराजस्य सहोदरः अस्ति, यमस्तु केवलं प्राणान् एव हरति, भवान् तु किं करोति? प्राणान् धनानि च हरति इति भवान् तदपेक्षया ज्येष्ठः एव। इदं तु स्तुतिरूपेण क्रियते खलु। एवमुच्यते चेत् अस्तु, अस्य इदं वैषम्यमस्ति, एतादृशक्लेशः अस्ति इति तु तत् अवगतमपि भवति, किन्तु खेदः अपि न भवति। भवान् अयोग्यः इति वदनापेक्षया भवान् तादृशयोग्यः पुरुषः अस्ति यत् इदं कार्यं कर्तुं भवताम् अधिकारः न दीयते इत्युच्यते चेत् भेदः अस्ति खलु। एवं मधुरेण यथा होमियोपति मेडिसिन् भवति, तद्वत् समाजस्य समुद्धारार्थं, समाजस्यैव न अस्माकमपि समुद्धारार्थं हास्यस्य उपयोगः भवति। यावदेव वयं हास्यं कुर्मः तावदेव अस्माकम् अपगुणाः ये वर्तन्ते तद्विषये अस्माकं बोधः भवति। तस्य मार्जनार्थं वयं प्रयासं कुर्मः। इदमेव हास्यस्य मुख्यं वैशिष्ट्यमस्ति।
इदानीं यदि वयं हास्यपरम्परां पश्यामः, हास्यसाहित्यविषये हास्यस्य तु आरम्भः, हास्यस्य बहुविधप्रभेदाः वर्तन्ते। कथं हास्यम् उत्पादनीयम् इत्याश्रित्य उपमादिद्वारा तु हास्यं भवति। वेदादिषु अपि तादृश्यः उपमाः वर्तन्ते यत्र हास्यम् उत्पादयति। एवम् इतिहासादिषु अपि यद्यपि स्पष्टतया केवलम् इदं हास्यार्थम् इति स्पष्टं न दर्शयति, किन्तु उदाहरणमुखेन इतिहासादिषु अपि तत् बहुधा दर्शितमस्ति। रामायणे यदि पश्यामः, हनुमतः लङ्कायां चेष्टाः याः वर्तन्ते, सीतामनुष्य यदा गतवान् अस्ति तत्र सः किं किं कीदृशं करोति इति कपिचेष्टाः याः वर्तन्ते तद्वर्णनम्, एवं कपीनां यद्वर्णनमस्ति युद्धकालेऽपि तेषां वर्णनं, तद्वस्तुतः एकया रीत्या तु हास्यम् उत्पादयत्येव। एवं महाभारते बहुषु प्रसङ्गेषु यथा विदुरोपदेशादिकं यदि भवन्तः पश्यन्ति तत्र तादृश उदाहरणानि वर्तन्ते यद् वस्तुतः अस्माकं हास्यं जनयति, हास्यद्वारा तद् बोधयति। इदमेव व्यङ्ग्यम् इत्युच्यते, साक्षात् न अन्यद्वारा तद् बोधयति। किन्तु हास्यस्य कृते एव संस्कृते एकः भागः एव वर्तते, नाटकेषु प्रहसनम् इत्युच्यते। नाटकेषु वस्तुतः विदूषकः इति सर्वत्र नाटकेषु उपलभ्यते, यस्य मुख्यं कार्यमस्ति हास्यं, हास्यद्वारा च सन्देशदानं तस्य मुख्यं कार्यमस्ति, सर्वत्रापि इदमस्ति। इदानीं वयं यदि आगच्छामः, नाटकेषु एव विशिष्टमस्ति प्रहसनमिति, यत्तु केवलं हास्यार्थमेव, नाम मुख्यरसः प्रहसने हास्यमेव भवति। हास्यद्वारा तत्तत् समाजे विद्यमानानां दोषाणाम् आविष्कारः प्रदर्शयति। एवं दोषः भवतामस्ति इति समाजस्य पुरस्तात् नाटकद्वारा तस्य आविष्कारः क्रियते, येन परं तस्य संशोधनं स्यात्। मुख्यतया अस्माकं बहुषु प्रहसनेषु अत्यन्तं मुख्यमस्ति मत्तविलासप्रहसनमिति, यत्तु 7मे शतके पल्लवराज्ञा महेन्द्रवर्मणा कृतं मत्तविलासप्रहसनमिति, तदेव स्वतन्त्ररूपेण प्रहसनरूपेण उपलब्धग्रन्थः इदानीं वर्तते। तत्र तदानीन्तनसमाजस्य कीदृशचित्रमासीत् इति सम्यक् चित्रणं लभ्यते। तदानीन्तनानां कापालिकानां, बौद्धानां, जैनानां, शैवानां च विषये तेषाम् उपहासः क्रियते तस्मिन् प्रहसने। एवं ततः परमस्ति प्रायः तस्मिन्नेव समाने काले एव भगवदज्जुकीयम् इति एकं प्रहसनमस्ति। तत्र तु विषयः अयमस्ति, द्वयोः परस्परं व्यामिश्रणं। काचित् गणिका मृता, तत्र तपश्शक्त्या कश्चन योगी तस्मिन् देहे प्रविष्टः। यमः दोषं ज्ञात्वा तां पुनः आनयति, तदा देहं तु अन्येन कृतः अस्ति, तर्हि योगिदेहे सा प्रविष्टा इति द्वयोः भेदेन यद् हास्यं जायते तत्र मुख्यः विषयः अस्ति। ततः परं प्रायः 12 शतके लटकमेलकम् इति, इदानीं यत्र यद् अस्माकं पुरस्तात् क्रियते लटकमेलकं, लटकः नाम धूर्तः, दुर्जनः इत्यर्थः, तेषां मेलकं, मेलनम् एकत्र ते आगत्य यत् कुर्वन्ति तस्य अयम् आविष्कारः वर्तते। एवं नटाटवः इति प्रहसनं वर्तते। तत्र एकस्य राज्ञः
सभायां ये एकैकः आगच्छन्ति तस्य दुर्नीतिः कथं सः चालयति इति तस्य स्वरूपं वर्णितमस्ति। एवम् अन्यान्यपि बहुविधप्रहसनानि वर्तन्ते। एतेषां सर्वेषां मुख्यम् उद्देश्यमस्ति येन प्रकारेण एवं एते दोषाः भवन्ति तर्हि एतेषां दोषाणां कथं वा निवारणं स्यात्, तदर्थम् एतेषां प्रकाशनम् आदौ अपेक्षते। तदेव हास्यरूपेण अस्मिन् प्रहसने क्रियते। एवं सुभाषितान्यपि यदि भवन्तः पश्यन्ति, सुभाषितानि बहूनि तादृशानि वर्तन्ते यत्तु वस्तुतः सुभाषितहृदया बोधयति किन्तु हास्यमेव जनयति। हास्यद्वारा तत्र बोधं जनयति, येन अस्माकं क्लेशः न भवति खलु। हास्यद्वारा चेत् अस्माकं क्लेशः, यतः वयं सर्वदैव परस्थः भूत्वा हास्यम् अनुभवामः, अतः अस्माकम् आत्मनि क्लेशः न भवति। तेन अस्माकं कृते शान्तिरपि भवति, बोधः अपि भवति। इदमुभयं तत्र सुभाषितादिना तत् क्रियते। तत्रापि हास्यस्य महान् उपयोगः कृतः वर्तते। यथा उच्यते तत्र दर्शयति, दारिद्र्यस्य अवस्थां दर्शयति हास्यरूपेण। हे दारिद्र्य नमोस्तुते, धन्योऽहं त्वत्प्रसादतः, लोकान् पश्याम्यहं सर्वान्, न मां पश्यति कश्चन। दारिद्र्यस्य स्तुतिं करोति, भवता सिद्धिर्दत्ता, अहं सर्वान् पश्यामि किन्तु कोऽपि मां न पश्यति। तर्हि दरिद्रः पुरुषः किम् अनुभवति इति तु अत्र अत्यन्तं व्यङ्ग्यरूपेण प्रकाशितमस्ति खलु। तस्य वचनं न कोऽपि शृणोति, सः अस्ति इत्यपि न गणयति। इदमेव तत्त्वं तत् प्रकाशयति, किन्तु अत्यन्तं हास्यरूपेण श्रुत्वा अस्माकं हासः आगतः। अतः एवं प्रकाशः अपेक्षते। पुनः कृपणेन समोदाता न भूतो न भविष्यति, अस्पृशन्नेव वित्तानि यः परेभ्यः प्रयच्छति। यः कृपणः अस्ति अत्यन्तं, सः तु स्वहस्तेन धनं न ददाति खलु, किन्तु सः वस्तुतः महान् दाता इत्युच्यते। यतोहि तस्य मृत्योः परं तु यः कोऽपि तत् स्वीकृत्य गच्छति। तर्हि स्वहस्तेन अस्पृश्यैव सः ददाति। वयं स्पृष्ट्वा दद्मः, अस्पृश्यैव सः ददाति इति तस्य माहात्म्यम् अधिकं वर्तते। एवं रूपेण सुभाषितान्यपि हास्यमुत्पाद्य अस्मान् बोधयति। अतः हास्यस्य ईदृशं महत्त्वमस्ति। इदानीं तादृशस्य एकस्य हास्यस्य रङ्गाविष्कारं वयं पश्यामः इति अत्रैव विरमामि। नमः सर्वेभ्यः। महोदयाय धन्यवादः। अल्पेन एव कालेन हास्यस्य स्वरूपं, हास्यभेदं, हास्यसाहित्यस्य उपयोगः, उद्देश्यं च किं वर्तते इत्यादि सर्वं मितया वाचा प्रकाशितवद्भ्यः तेभ्यः पुनः धन्यवादाः। सम्प्रति अद्यतनीय अनुष्ठानस्य इदम् अन्तिमम् उपस्थापनं तत्र 12 शतके कविवर शङ्खधर कृतं लटकमेलकाख्यं प्रहसनं विभागस्य स्नातकोत्तरछात्राः काक्वा उपस्थापयिष्यन्ति अस्मत्पुरतः। तदर्थं विश्वरूपादयः छात्राः आहूयन्ते। सम्प्रति आरभ्यते लटकमेलकम् इति प्रहसनम्। प्रथमोऽङ्कः गौरी चुम्बन चञ्चलाञ्चलवलच्चन्द्रप्रभामण्डलम् व्यागल्गत्फणिकुण्डलं रतिरस प्रस्फिण्डगण्डस्थलम् प्रौढप्रेम परम्परा परिचय प्रोत्फुल्लनेत्राञ्चलम्
शम्भोरस्तु विभूतये त्रिजगताम् उन्मत्तगङ्गं शिरः। अलमति विस्तरेण यतः गोविन्ददेवः प्रथितः पृथिव्यां श्रीमान् महामाण्डलिकाधिराजः कविप्रियो नाटकदर्शनार्थम् आदेशयन्मां रणरङ्गमल्लः। यदद्य वसन्तसमयसमुचितेन कविराज श्री शङ्खधर विरचितेन लटकमेलकनाम्ना प्रहसनेन अस्मान् विनोदय इति। अस्य च सकलराजचक्रवाल कुलकमल वनविकास भास्करस्य प्रत्यर्थि पार्थिव महार्णव मथनाकुलित दिक्कुञ्जर कदम्बस्य अर्थिजन तापस्करस्य आज्ञा कस्य न करणीया। तथा हि निस्त्रिंशत्शतकुम्भिकुम्भविगलन् मुक्ताकलापाङ्कुराः कङ्कालामलकर्पराः पतदश्रेक् पङ्कप्रलीप्तोदराः मज्जद्भूधरकोटिमन्मथकला दत्तारिवीरश्रियो येनैता विहिताः पयोधिविषमा भीमारणुक्षोणयः। अपि च येन गभीरे समरे रिपुगणमुन्मथ्यमार्गणैरगणैः मार्गणनिवह विलब्धाश्चित्तचमत्कारकारिणः करिणः। अये कोऽयम् अनेक पंडित मंडितायां सभायां कविराजतां नाटयितुम् उद्यतः। अलमति प्रलपितेन यतः चित्रं चरित्रं स्खलितव्रतानां शीलाखरशङ्खधरस्तनोति विद्वज्जनानां विनयानुवर्ते धात्रे पवित्रे करणः कवीन्द्रः। किञ्च गोविन्दराज पुरस्कृतायाः सरस्वत्याः कुतो दुर्जनतर्जनावकाशः उक्तं च तेनैव कविना वक्रा विश्वविरोधिनः कतिपये दित्राः पवित्राशयाः क्रूरोक्तिप्रकरोद्भुरास्त्रिचतुरा दोषोन्मुखाः पञ्चशाः दृष्टक्वापि लसद्विजिह्वदमन व्यापारलीलानिधेर् गोविन्दादपरः परः परगुण ग्राह्येन कश्चित् पुनः। अन्यच्च कतिपय निमेषवर्तिनी जन्म जरा मरण विह्वले जगति कल्पान्तकोटिबन्धुस्फुरति कवीनां यशः प्रसरः। मुखकमलं परिचुम्बन् अलिभरधर दलित पद्मिनी निभः अयम् उपसर्पति मन्दश्चन्दनवन पावनः पवनः सूत्रधारः आकाशे कर्णं दत्वा। द्विमुखानां पटुडिण्डिमगो मुखझिल्ली मृदङ्गपटहानाम् अयमपरश्रुतिहारी विहरति गगनाङ्गणे निनदः। पुरो अवलोक्य अये दन्तुरायाः कुट्टन्याः पुरतो भुजङ्गसङ्गीतकं वर्तते तद् उपसर्पामि इति निष्क्रान्तः। ततः प्रविशति दन्तशूलग्रामीणा दन्तुरा नाम कुट्टनी। दन्तुरा परिक्रम्य अवलोक्य च येष समत्तकलकण्ठकलाकलकुलितदशदिङ्मुखो वसन्तसमया समारम्भ वर्तते तत् किं न गृह्णाति वन्दकीकृतं भूतिभाजनं दधिहदा ग्रामीणस्तपस्वी अज्ञानराशिः। अन्यच्च इग्गहुलीग्रामीणेन जटासुरदिगम्बरेण नेच्छिता पिच्छिका सुण्डिबालग्रामीणेन सभासलिना महोपाध्यायेनापि बन्धकं कृत्वा रत्नडिङ्कां त्यक्त्वा दुरिडौलीग्रामीणस्य स्फुङ्कटमिश्रस्य निरक्षरं शास्त्रपुस्तकं प्रवहे पतितम् हडिवाडीग्रामीणस्य निरक्षरसुतस्य जन्तुकेतुर्महावैद्यस्य रत्न औषधकण्डिका मूषकैः खण्डिता टिक्कौडबालग्रामस्य मुखमण्डनेन कुलव्याधिना वटुकेन वन्दनं कृत्वा न प्रार्थिता धोतिका निस्सन्तान ग्राम सरोवर राजहंसेन संग्रामविसरेण रावोत्तराजेन वन्दकं कृत्वा शुनकस्य पानीयं दत्तम्
बडहुलि ग्रामीणस्य बडडगासारस्य ठकश्रेष्ठिनो लेखसम्पुटिका प्रवाहपतिता चमरसेन विहारवासिना तेन वन्दिना व्यासनाकरेण निर्धारितं पट्टशाटकं तदेतद् दुर्विदग्धैः भण्डितास्मि भणितं च केनापि। दुष्टभुजङ्गो यो निजगृहे लज्जितो दुष्टस्नेहो यो दानविवर्जितः सकुरूपो यो हृदये न रोचते प्रस्तरकठिनो यो निष्ठुरं वदति वामागमाचारविदां वरिष्ठः परापकारव्यसनैकनिष्ठः अयं स वेदार्थपथप्रदीपः सभासलिः कौलकुलप्रदीपः। नेपथ्ये साहसम्। अये आश्चर्यम् आश्चर्यम् इदानीं कुट्टनी भवनमलङ्क्रियते महामहोपाध्यायेन दाम्भिकचक्रवर्तिना महाहवपालिना निन्दितवनमालिना तिमिराकुलनयनेनापि परदोषदर्शिना सभासलिना। ततः प्रविशति कुलव्याधिवटुकेन अनुगम्यमानः सभासलिः। भो भो कुलव्यधे क्वसा दन्तुरा कुट्टनी? एषा सा वशीकरणमन्त्रं जपन्ती भुजङ्गमार्गं मार्गयमाना वर्तते। सभासलिः ताम् अवलोक्य स्वगतम्। अन्तर्निमग्नं नयनद्वयेन क्वचित् प्रयातं नवयौवनेन भग्नौ कपोलौ पतितं कुजाभ्यां मन्ये भयान् मन्मथसायकानां किञ्च भुजङ्गदंसव्यसनाकुलाय दन्ता बहिर्गा इव दन्तुरायाः बन्धानुसङ्घानपरायदीया पाशोपमाबलगतिकर्णपाली। प्रकाशमुपसृत्य कर्णौ स्पृष्ट्वा साहसं वामपाणिना अहम् अभिवादये। मदनमञ्जरी ते प्रसीदतु एतत् भद्रासनम् उपविशतु उपाध्यायः। सभासलिः उपविश्य अये दूरतः एव अस्माभिः आकर्णिता वसन्तगीतिः तत् क्वसा मदनमञ्जरी? उपाध्याय यदि तव चरितं कलहप्रिया ज्ञास्यति तदा युष्माभिः किं कर्तव्यम्? साहसं दन्तुरा। एतेषां कलहप्रिया नाम प्रणयिनी। अथ किम्? मदनमञ्जरी इतः स एष सभासलिने नाम उपाध्यायो यस्य कलहप्रिया नाम गृहिणी। मदनमञ्जरीम् अवलोक्य सभासलिः अये रोषोऽपि लीलावतीनां चित्तमुन्मादयति तथा हि आनन्दकारी मदनज्वरदर्पहारी पीयूषपङ्कपरिहासरसानुकारी प्रेम प्रसारे परमाभ्युदयानुकारी वामभ्रुवाम् अहः किन्न मनोविकारी। अये दन्तुरे अद्यैव कलहप्रियया समम् एतेषां दशनादशनी नखानखी करचरणनिर्बन्धभीषणः महाहवः संवृत्तः ततः दर्भीखण्डेन ततः अलातखण्डेन ततः पीठिकया ततः हण्डिकया एषः उपाध्यायः हत्वा निस्सारितः। सस्मितं दन्तुरा। उपाध्याय तत् किमीदृशिनो युष्माभिः सङ्गमो विहितः? नष्टाग्निक्षत्रियसुता मच्छरहट्टा ग्रामीणा मासोपवासिनी किन्तु राक्षसी वाति प्रगल्मा वृद्धा च अत एवाहं पतित कुचस्पर्श भीतः प्रबलतर निर्वेद दत्रायातः। युक्तमिदं युष्माकं महापण्डितानाम्। पुनः सभासलिः मदनमञ्जरीम् अवलोक्य हठाक्रान्तं नीलोत्पलदल विशाल लसदृशः त्रिदा मध्यं बद्धं बलिभिरवलं वीक्ष्य विधिना प्रबन्धकोऽप्यस्य स्तनकलशयोर्चारुरचना नितम्ब्र प्राग्भारा
दलसगमन क्लेशदमनः अपि च हर्षत्फुल्लकपलोया स्तनभरव्यालोलया बालया हेमाम्भोरुहवक्रया दरदलनेत्रोत्पलप्रान्तया दृष्टश्चेदनया कुपत्रविषमैः सन्धानबन्धाकुलैः किन्न स्याद् मदनोऽपि पुङ्खितसरैर्व्यावृत्य लक्षीकृतः। दन्तुराम् अवलोक्य सभासलिः अये कुतो जङ्घाभ्रण व्याकुलिता भवति। संग्राम विसरेण राउत्तरादेन वन्दके शुनको दत्तः तेनाहं भक्षितास्मि। कुलोभ्यथे समाहूयतां जन्तुकेतु नाम महावैद्यः। एतस्याः गभीरनाभिव्रणानां विषमः उपचारः। अयम् अविदितः किं भवत्या? अविलम्ब कूपझम्प क्वटुरटिता कुलितदिङ्मुखो मुखरः कुत्सितकरग्न ग्राम कुधियाम् अवधि कुलव्याधिः। भो उपाध्याय, एतादृशः कोऽपि वैद्यः व्याधिवन्दकः नाकर्णितानि भवता जन्तुकेतोः निवारित प्रशसनी उपाचारवचनानि तथा हि उत्काशे कंठदाह प्रचुर घृतपय पानमामज्वरार्ते रक्ताकृष्टि कृशाना मुदय भरहरा कर्कटे सक्तुमिश्रा पथ्यापथ्यातिसारे दृशि सरुचि पुनः क्षारचूर्ण प्रयोगः तत्तन्मिथ्योपचारै तरुणयति यमाडंबरं जन्तुकेतुः। ततः प्रविशति जन्तुकेतुः। व्याधयो मदुपचार ललिता मत प्रयुक्तम अमृतम विषम भवेत् कियमेन सरुजां किमौषधैः जीवित हर्तरि पुरस्थिते मयि। महावैद्य, मदन मंजय्या गले मीनकंटकं लग्नं वर्तते, तत्र किं क्रियते? जन्तुकेतुः सगर्भम्। दृष्टप्रत्ययः तावदुपचारः। पूर्वम् उष्ठस्य गले कर्कटी लग्ना आसीत्, तस्मादस्मत् पित्रा कुटुम्बकेतुना निरक्षरेण उष्ठस्य मुखं बन्धयित्वा दृढतर रज्जुराभिघ्र्याकृष्टं ततः मुखात् विगलिता कर्कटी। तद् एतस्यापि मुखं बन्धयित्वा किमिति नाकृष्यते? ततः तस्याः हसन्त्या मुखात् विगलितं मीनकण्टकं ततः सगर्भं जन्तुकेतुः। अवधार्यताम् अस्मदुपचार चातुर्यम्। जन्तुकेतो महाप्रयत्नेन क्रियताम् अस्याः उपचारः। अस्मादनुष्ठितायाः अस्याः गुह्यागारेऽपि भविष्यति विशेषः। निवेद्यतं तदुपचारः। श्रूयतां चरकमतं यस्य कस्य तरोर्मूलं येन केनापि पेषयेत् यस्मै कस्मै प्रदातव्यं यद्वा तद्वा भविष्यति। अद्येह हट्टे रोदनकलकल संवृत्तः तत्र किं भवदुपचारः सञ्जातः? नहि नहि, भवद्भिरेव यदि तत्र स्वस्तेन कृतं स्यात्। नहि नहि। आर्य, यदि युवां द्वौ अपि तत्र न गतौ तत् किं वज्रेण मारितः वणिक्तनयः? अहो दुर्दैवमस्माकं निर्व्याधय सकल नगरप्राणिनः अहो धिग्व्यवहारं बर्बरपुरस्य यद् वैद्यैव मृतखट्वाम् उद्वहति अतः एव अस्माभिः उद्वहन भारभयात् गजवैद्यकमपहाय बालतन्त्रमभ्यस्तम्। बालस्य हि मृतस्य सुकरमुद्वहन् किञ्च श्मश्रूसुचय संशय विध्वंसी जलज्वलन भाजनं नोपसर्पति चेदग्रे मृतं मुञ्चति किं भिषक्। अहमपि अभिमत नियमः स्वस्त्यानार्थं प्रजामि। कीदृशः ते नियमः? यत् करटकश्राद्धे अन्यस्य प्रवेशो न दीयते अयमेव अभिमतो नियमः सर्वत्र। महावैद्य, तिमिराकुलेन मे नयनेन पश्यतः तद् औषधं भण। चक्षुरोगे समुत्पन्ने तप्तफालं गुदेन्यसेत् तदा नेत्रोद्भवां पीडां
मनसापि न संस्मरेत् अपि च अर्कक्षीरं वटक्षीरं स्नुहिक्षीरं तथैव च अंजनं तिलमात्रेण पर्वतोऽपि न दृश्यते दन्तुरां प्रति जन्तुकेतुः यद्दूरं पश्यसि वटवृक्षं या हे अत्र वटवृक्षो अपि अस्ति किम् वैद्यः एव तिमिराकुलः तद् गृढितम् उपचारेण। जन्तुकेतुः मदनमञ्जरीम् अवलोक्य स्तनकलशाभ्याम् आभ्याम् अमुना गुरुणा नितम्बबिम्बेन कस्य च मन्मथ दीक्षा विधिना हृतं चेतः परिवृत्य जन्तुकेतुः वशीकरण मारण मोहन स्तंभनोच्चाटनम् औषधम् अनुसरामि इति निष्कान्तः। नष्टश्रुतिर्व्यक्तभुजङ्गसङ्गः सङ्गीतकानन्दविनोदबन्धुः विक्रीतलज्जस्मरबाणवर्ती जटासुरस्तस्करचक्रवर्ती ततः प्रविशति मिथ्यासुरो नाम दिगंबरः। अर्हन् नर्हन् अज्ञानराशिना तपस्विना अनपराधा मम छागी निहता तदहं विचारस्थानमागतः। किमङ्गरागाभिमुखः कपाली द्विजिह्वदोषाकरधूर्तमूर्तिः विक्रीतलज्ज रमयन् भुजङ्गान् अज्ञानराशिः समुपागतोऽयं ततः प्रविशति अज्ञानराशिः। मया सा पुष्पवाटिकायां चरन्ति छागे निहता तदिदं विचारयतु सभासलिरुपाध्यायः। सभासलिः सविमर्शं विचार्य यदा ज्ञानपूर्वं छागिवधः कृतः तदा मूल्यं दातव्यं नो चेत् न किमपि। अज्ञानराशिः सरभसं मया छागे इति न निहता किन्तु वत्सिकेति ज्ञातम्। तर्हि जितमज्ञानराशिना तद्गृहाण जयपत्रं तपस्विना मुना सत्यं जितमज्ञानराशिना जटानां कुलटानां च यत्रैकत्र समागमः। ततः अज्ञानराशिः सक्रोधम् अये मामुपहसति उपाध्यायः अह ब्राह्मण्यं विनापि परमप्रतिष्ठा प्रकर्षस्ते रे रे विशाल तिलकारंभ दंभक्षोभ कलानिधे राजवेश्म सरक्कंक रंककेनोपमीयसे। सभासलिः सकोपम् कोऽपि नवानपि जटापटलाकुलोऽपि भालस्थलस्खलित भस्म कनारुराक्षः उन्मादबन्धुरूपणीय गलेक्षमालाम् उन्मार्ष्टिवारवनिता जघनं जघन्यः। युष्माभिर्लज्जा कुत्र विकृता अद्यैव हट्टे महाजनपुरतः सुशीलादेव्या सुवर्णदाम्ना कृता। अज्ञानराशिः मदनमञ्जरीम् अवलोक्य नेत्रानन्दभुव प्रमोदवसते रस्याकुरङ्गे दृशस् तन्वङ्ग्यास्तनशैलमूलविलसन् मुक्तालतापाशितः विस्तीर्णे जगनस्थली परिसरे व्यामोहलीलाभर भ्रान्तस्वान्तकुरङ्गयास्यसि कुतः पञ्चेषु बाणार्दितः। परिवृत्य अज्ञानराशिः दुर्दैवादवधीरिता रतिपतेरानन्दकन्दस्थली प्राप्ता कल्पलता कथं कथमपि स्थानान्तरे विस्मृता विज्ञाता न मया जडेन पुलकैरावेदिता विह्वला बालापाङ्गतरङ्गभङ्गिमकला लीलानिधि प्रेयसी। ततः प्रविशति मिथ्याराशिः भो भोः सकल तपस्विनी मुखमण्डनायाः युष्माकं तपस्विन्याः प्रसववेदना वर्तते तदागच्छत। अतिरवसात् भस्म विकिरन् अज्ञानराशिः तत्प्रसवकुशला काचिदन्विष्यताम्। वयमेव प्रसवकर्मणि निपुणाः। ततः प्रविशति पुत्रहस्ता तपस्विनी। सभासलिः परिवृत्य अवलोक्य च अहो भस्माङ्कुरस्य रमणीयता किंच आदन्तजननात् सद्य आचुरान्नैशिकी क्रिया तिरात्रमा व्रता देशात् दशरात्रमतः परम्। परिवृत्य दिगंबरः दन्तुरे अहं कामाकुलः मदनमञ्जरी निमित्तमागतः तद् गृह्णातु भवती अल्पमूल्येन सुवर्णघटितमर्हन्तम्।
दन्तुरा तपस्विनीं प्रति। भो भुजङ्गराज युष्माभिः जटासुर वशीकरणमन्त्र शिक्षितः। मयैव वात्सल्यात् उच्चाटन मोहन मारण रण्डा वशीकरण तंत्र अस्मै प्रदत्ताः। तैरेव मन्त्रैरहं धर्मचरणशीलायाः कुट्टनीरक्षस्याः मुखगन्धरे पतितः। विमना मदनमञ्जरी तदोत्र कुरूपो मलपङ्कमिश्रितस्य निस्सायताम्। जटासुरः सरवसं लगुडम् आदाय मयैव निस्सारयितव्याः सर्वे। तदयं मुष्टिलगुडन्यायः। सभासलिः पुरोऽवलोक्य अहो पाण्डित्यं पुनस्त्रिदण्डः पुनरेकदण्डः पुनः पुनर्वञ्चकतामुपेतः तपस्वितामेत्य जटासुरोऽयं नग्नो भवद्वञ्चकचक्रवर्ती। पुनरवलोक्य च युक्तमुक्तं केनापि उभावप्यश्रुतग्रन्थो उभावपि जडात्मको अहो महस्य माहात्म्यं यदेकशिष्यताङ्गतः। प्राचीमवलोक्य अये हसाङ्ककर निवारित तिमिर मनोहरा दिशः तथा हि एष स्वर्गतरङ्गिणी जलमिलद्दिग्दन्ति दन्तद्रुति राजद्राजत कुम्भ विभ्रमधर सितांशुरभ्युद्गदः हंसीयत्यमलाम्बुजीयति लसड्डिण्डीरपिण्डीयति स्फारस्फाटिककुण्डिलीयति दृशाम् आनन्दकन्दीयति। इति निष्क्रान्ताः सर्वे। लज्जाविक्रयो नाम प्रथमोऽङ्कः अथ द्वितीयोऽङ्कः। ततः प्रविशति विश्वासघातकनाम्ना मित्रेण अनुगम्यमानः निस्सन्तानग्रामीणः सङ्ग्रामविशरः नाम रौद्रराजः। सङ्ग्रामविशरः सहर्षं कुट्टनीं वामपाणिना प्रणम्य उपविशति। पुत्रक चिरञ्जीव। सङ्ग्रामविशरः मदनमञ्जरीम् अवलोक्य एतानि तानि हरनेत्रशिखि प्रबन्ध दग्धस्मरव्रणविनाशरसायनानि केशान्न विस्मयकराणि नितम्बिनीनां विश्वप्रियाणि नयनार्धविलोकितानि। अहो आश्चर्यम् मुखरन्नूपुरयुगलं प्रथयत्यभिसारमायताक्षीणाम् इति निर्मुखयोस्तनयोर्मध्यन्न त्यजति पञ्चशरः किञ्च नूनमुन्मादयन्त्येत नपुंसकमपि स्त्रियः यदश्रान्तकुचोपान्त यातायात परं मनः। ततः प्रविशति विश्वासघातकः। उपत्सति पक्ष्मलाक्षी लक्ष्म्या गभीरजलधी जलवासम् आलिङ्गनपरिचुम्बनरहितं गौर्या सौभाग्यम्। सङ्ग्रामविशरः दन्तुरां प्रति मातः भुजद्वयोर्पार्जितं यद् अस्मदीयं तद् युष्मदीयमेव किन्तु ममाद्य नरपतिपुरतः राजवाहनतुरग प्रार्थनरसिकस्य मदनमञ्जरीदत्तहृदयस्य सङ्ग्रामावसरे विसरसंवृत्तः। यदि स राजा राजवाहनं प्रयच्छति तथा राउतराजसङ्ग्रामविसरेण किं कर्तव्यम्? संग्रामे तदेव आरुह्य पलायनं विधेयम्। राउतराज युक्तमिदं युष्माकम्। सङ्ग्रामविशरः मदनमञ्जरीम् आलिङ्ग्य कोऽयं व्याजविधिः पुनः पुनरसौ वक्राकटाक्षच्छटा कम्पस्वेद परिश्रमैरनुपमैः एभिः किमुच्छृङ्खलैः प्रस्तावान्तरजल्पितानि सरला दृष्टिं स्मितं संवृतं तन्वङ्ग्यास्त्रियुगीण सारममृतं मोक्षः फलालोपमः। ततः दन्तुरां प्रति तत्कुत्र बन्धकीकृत सारमेव मे स लोहशृङ्खलां भङ्क्त्वा मां न ज्ञायते कुत्र गतः। समय विश्वासघातक पुरतः एव टङ्कशतेन कृतः सर्वाखेटक चतुरः पितृवदस्मन् पुष्णाति अति दुर्ललितया जनन्याः क्रोडे स्वपिति बालकैः सह क्रीडति चुम्बति मुखाम्बुजानि
तन्मित्र विश्वासघातक प्रबोधयेनाम। विश्वासघातकः कुट्टनिकर्णमुपेत्य अनेन विकृतेन पञ्चवराटिका अपि न लभ्यन्ते, अन्यच्च मदनमञ्जरीं गृहीत्वा पलायितुमिच्छति। यदि अन्यथा तदा ते पादयुगलं स्पृशामि, अथात्मानः पितरं बध्नामि। एतस्य सुवर्णकलशो वर्तते, तं तावत् गृहाण, त्वया मया अर्धमर्धं विभज्य गृह्यताम्। एषा पुनः निस्सार्यतां दुर्जनः। यदि न एतादृशा यूयं तत् कथं मदनमञ्जरी रात्रिदिनौ युष्माकं गुणगणं स्मरति? भो भो मित्र विश्वासघातक, निवेदय मम निस्सन्तान ग्रामीण पट्टकम्। तस्य ग्रामस्य वराटिका द्यूतसम्बन्धेन मयैव गृहीता, अन्यत् पुनरादाय निवेदयतु इति पत्रं समर्पयति। सङ्ग्रामविसरः मुखं प्रसार्य पठति। वाताली मृतचटकैः सूकरबिङ्मिश्च मृतकवस्त्रैश्च पवनानि तदलैरपि विक्रीतैः किन्न धनलाभः। वृद्धां जननीम् उपनीय कुट्टनीं प्रति सङ्ग्रामविसरः। अस्मदाखेट कौतुकं शुना विना न भवति, तदम्बैव कतिपय दिनानि यावदस्तु बन्धके, अनया च प्रतिदिनम् अवहितया सकलं दासी कर्म कर्तव्यम्। पुनः मदनमञ्जरीम् अवलोक्य सानन्दम्। प्रस्खलतु निबिबन्धः स्विद्यतु जघनं प्रवेपतामङ्गं, तदपि भुजङ्गमनोज्ञा स्मरसम्पल्लं पटाकुलटा। सोद्वेगम्। विज्ञाताः तावद् विश्वासघातकाधिष्ठिता निजग्रामादयः, तत्प्रार्थ्यतां ऋणार्थं साधुर्झकटकसारः। ततः प्रविशति झकटकसारः। संग्रामविसर क्रीतशूनकस्य यदि कपर्दका न भवन्ति तदा मातरं विक्रीय कुक्कुरकपर्दकान् प्रयच्छ। ऋणार्थस्य मम तावत् 15 पणानि उपनयतु भवान्। संग्रामविसर अस्मान् मर्यादया गृहाण कपर्दकान्। सङ्ग्रामविसरः सविषादम्। कीदृशी ते व्यवहारमर्यादा? झकटकसारः संस्कृतम् आश्रित्य। द्विगुणग्रहणेच्छायां ताम्बूलं नैष्टिकीं कलां भजन्ते ग्राहकाः पूर्वं राजपुत्रगतागतैः। दन्तुरा सोद्वेगम्। अनेन लटकमेलकेन उपहासिता मदनमञ्जरी सर्वेपि वचनासार भणितमपि न प्रयच्छन्ति। परधन निवृष्टदृष्टिः मिथ्याशुक्लतमोमय जगति शीतदशन किरणधोर धरणी धौत दिगन्तः परिस्फुटति। अपि च ब्राह्मण्यदर्प परिपृष्ठ विरञ्चिलीलः शम्भोरभिव्रतविधौ उपहासशीलः कृपाम्बुधौत कपिलाम्बरवेशवर्ती दम्भः प्रियः स्फुरति वञ्चकचक्रवर्ती। ततः प्रविशति मिथ्याशुक्लः। मिथ्याशुक्लः परिवृत्य अवलोक्य च। आर्ये न भेतव्यं स्वाधीनैव लटकमेलकमण्डली, तथा हि अज्ञानराशिर्व्यसनाकरोऽयम् अयं कुलव्याधिरुपाधिपूर्णः जटासुरोऽयं भुवि जन्तुकेतुः विश्वासघाती न हि कश्चिदन्यः। सकोपं मिथ्याशुक्लः। परापकारो शून्यो यः क्षणार्धमपि तिष्ठति सलोहकारभस्त्रैव श्वसन्नपि न जीवति। मदनमञ्जरीम् अवलोक्य स्वगतम्। उल्लङ्घ्य व्यासवाक्यामृतरससरसिंहो विश्वमव्यामभव्यां ज्ञात्वा हेयान् सहजरिपुगणान् वीक्ष्य सभ्यान् सेवामुन्मुच्य शम्भोर्जगदभयकला शासनव्यग्रपाणेः मोहालीलावतीनां व्यसनभुवि नरीनर्ति चेतः परेतः। गुरोर्गिरः 5 दिनान्युपास्य वेदान्तशास्त्राणि दिनत्रयञ्च अमी समाघ्रात वितर्कवादाः समागताः पुङ्कटमिश्यपादाः। तथा प्रविशति पुङ्कटमिश्यः। अये प्रासादशिखरप्राङ्गणाम् आरूढा मदनमञ्जरी, तथा हि उद्ग्रीवयन् धरणिमण्डलम् अप्रयत्ना आवर्जयन्नमृतवृन्दमुखाम्बुजानि अस्या विनोदयति कस्य न चित्तवृत्तिं
प्रासादशैलशिखरप्रणयीमुकुन्दुः भोः पुङ्कटमिश्राः युष्मान् अभिवादये। पुङ्कटमिश्रः उच्चैः दीर्घायुर्भूयाः। ततः उपसृत्य कुशलं भवतां शुण्डबालग्रामनिवासिनाम्। युष्मत् प्रसादात् किं व्याख्यायते भवता? चोदनालक्षणोऽर्थो धर्मः इत्यत्र सूत्रे धर्मनिर्णयं विधाय अष्टाकपालं हविर्निर्वपेत् स्वर्गकामः इत्येवम् आदिभिः युक्तिभिः साधनाधिकरणं व्याख्यायते अस्माभिः। पुङ्कटमिश्रः सहर्षम् वत्स मिथ्याशुक्ल महामहोपाध्यायोऽसि। ततः सविमर्शम् अहः ब्राह्मण्यं विनापि परमः प्रतिष्ठापकर्षः। तथा हि राढीयवचनरचना एष व्याकरणं न वेत्ति न कृतः काव्येष्वनेन श्रमः। श्रुत्वा चामतिभट्टवार्तिकगिरः स्नाति स्पृशं सत्तद्विदः। चण्डालानिव तर्कशासनपटो नैयायिकान् मन्यते राढीयैरतिहर्षगद्गदगलैः प्राभाकर श्रूयते। मिथ्याशुक्लः सकोपम् अद्य अस्मद्यज्ञागाढवार्ता नाकर्णिता भवद्भिः तथा हि संसिक्ते कुसवारिणामखपतौ ब्रह्मण्युपान्तस्थिते यज्ञागाढगताः कथमपि स्पृष्टाः किमिन्द्रादयः कोणस्थोऽपि पुरस्कृतोऽपि यजुषा गौरीभुजङ्गो मया हव्यासाविकलः कपालिकधिया निष्कासितो धूर्जटिः। किञ्च विषमैव भवतां वाचोः युक्तिः ढुण्ढौलिग्रामनिवासिनां पृच्छामि तावत् एकदण्डमतम् अभ्यस्तं भवद्भिः तत् कथं मिश्रता भवताम्? व्याख्यायते अस्माभिः कर्ममीमांसा ब्रह्ममीमांसा च अतो दर्शनद्वयज्ञानाद्वयं मिश्राः। अये परस्परा विरोधात् एकमेव दर्शनं तत् कुतः मिश्राविधानं? किञ्च वेदान्तवादिनां भवताम् अप्रामाणिकम् अद्वैतं प्रामाणिकं वा? प्रमाणम् अस्ति चेत् द्वैतापत्तिः अथ प्रमाणं नास्ति चेत् कथम् अद्वैतोपलब्धिः? अस्त्येव प्रमाणं किन्तु अभिन्नम्। तदेव प्रमाणं तदेव प्रमेयम् इति गंभीरा वेदान्तचर्चा। अलमति शुष्कचर्वणेन मदनमञ्जरी स्वस्त्यनर्थं वयमागताः। मदनमञ्जरीम् अवलोक्य मिथ्याशुक्लः किन्नेत्रयोरमृतवर्तिर्यं विधातुः आद्या किमद्भूतशरीरविधानलेखा संसारसारमहत्त्रिजगत्पवित्रं तद्रत्नमेतद् उपसर्वति पङ्कजाक्षी। अपि च एतस्यास्तनभारभङ्गुरमुरः पीनानि दम्बस्थली मध्यं मज्जति नाभिगर्तपतितं नाभ्यं बलं चुम्बति धैर्यं देहि मनः कुरङ्गपुरतो रोमावली वागुरा तत्किं भावि गतागतव्यसनिनः किं वा विधेयं विधेः। ततः सहर्षम् पुनः अवलोक्यताम् इयम्। पुङ्कटमिश्रः ताम् अवलोक्य लावण्यामृतसरसी ललितगतिर्विकचकमलदलनयना कस्य न मदनशरासनविधुरमनस्तापमपहरति। अपि च तैस्तैर्बन्धप्रबन्धैः कतिगति न कृता जागरा नागरीभिर्नीतः कामप्रतिष्ठां रतिरवस रसप्रार्थनाभिर्नवाभिः तन्वीयं किन्तु नीलोत्पलदलयुगलप्रोज्ज्वल स्निग्धदृष्टिः निर्व्याजैरङ्गहारैरुपचरति चमत्कारमन्तर्गभीरम्। अरे नरवसो विषमाः शृङ्गारकथाः अतिसन्निहितमदनचेष्टानुवादिनः उक्तिरेव ते ग्राम्या तद्विशेषरहितैश्च वचनैः न किञ्चिदुक्तं भवति। तथा हि यज्जल्पितं किमपि यच्च विलोकितं यद् आज्ञाप्रदानमसकृद् भुजवल्लिबन्धः प्रत्यङ्गचुम्बनकलाकलहानुवृत्तिः एतत् सुखं तदधिका मदनस्य सृष्टिः इति अन्योन्यं कलहं कुरुतः। ततः मिथ्याशुक्लेन गलहस्तं दत्त्वा निस्सारितः पुङ्कटमिश्रः। ततः प्रविशति चमरसेन विहारवासी व्यसनाकरो वन्दी। व्यसनाकरः पुरः अवलोक्य हा धिक् कष्टं
पृथुजघनया रजक्या विना रजन्यां समुत्खातनिधानस्थानमिव विभाति भवनं तथा हि अनङ्गमङ्गलारम्भ कुम्भाविवपयोधरो कस्य नार्तिहरो तस्याः करपल्लवसङ्गतो अपि च सप्रेमप्रसरः प्रमोदमधुरः पीयूषवर्षोत्करः सान्द्रानन्दकरा स्मरज्वरहरास्तास्ताः कलासुभ्रुवः प्रातर्विफलयन्ति न स्मृतिपथा रूढा निगूढा मनः कृत्या कृत्यविचारनिष्ठुरकथा सम्बन्धगन्धच्छिदः परिवृत्य दिगंबरः। अरे रे भिक्षुक दूरं गच्छ असदृश जातिस्पर्श दूषितोऽसि। धेङ्मूर्ख जातिरेव नास्ति तथा च सुगतमतानुगं वचः एतासु पञ्चस्वभाविनीषु प्रत्येकबोधस्फुटमण्डलीषु साधारणं षष्ठमिह क्षते यः शृङ्गं शिरस्यात् मन ईक्षते सः किञ्च अस्मान्मते क्षणिकाः सर्वे भावाः न हि आत्मा स्थायीति तत् नः कुत्र राजकीदूषणम्। तत्किं दत्तः दोषः उपपन्नो नास्ति वा। विनाशशीला सर्वे भावाः जायन्ते। अरे रे भिक्षुक उत्पत्तिक्षणः विनाशक्षणः इति परम्परा विरुद्धं तद्भिन्न उत्पत्तिक्षणः इति भिन्नो विनाशक्षणः इति। ततः सवासलिः सहासम्। शृणोति श्रुतिहीनोऽपि जातिहीनोऽपि जातिमान् स्वीकृतसनभङ्गोऽपि जेतुमन्यं समीहते। धिङ्मूर्ख किम् अनेन शब्दच्छलेन अहं पञ्चाख्यानपठनार्थं दन्तुरया समाहुतः तत्किम् अनेन वृथा भिक्षुकलहेन। तत्किं तत्र गतो भवान्। व्यसनाकरः अश्रुत्वैव मदनमञ्जरीम् अवलोकयति। किमपि किमपि कापि लभ्या सखीभ्यः पृथुशिथिलनेत्र प्रान्तकान्तैर्वचोभिः उषसि सुरतसम्पत् ताण्डवाडम्बराणि प्रथयति शिथिलाङ्गी कस्यचित् पुण्यभाजः। ततः कलहं कृत्वा दिगंबरेण निस्सारितः व्यसनाकरः। दिगंबरः परिवृत्य भोपाध्याय महाभाग अहं कामाकुलः विवाह श्रद्धालुरेषापि कुट्टनी तरुणीव प्रतिभाति तन्मम कृते प्रदानेन प्रसीदतु मदनमञ्जरी पुनः युष्मदनुरक्ता भवतु। सभासलिः ततः सङ्केतस्थाने मदनमञ्जरीम् अवलोक्य स्वगतम्। आयतासि कथं नमामि चरणो वासस्खलत्युरुतो मामालिङ्गमृगेशने शनमिह व्यालुप्यतां सम्भ्रमः इत्यासन्नरते स्तरङ्गृतदृशक् कम्पाकुलयः पुनः तस्यात् स्याद् अभिसार एष समयः स्वप्नेऽपि शान्तिः कुतः। ततः दिगंबरं प्रति सवासलिः युक्तमुक्तं भवता किन्तु दन्तुरां स्वीकारयामि तावत्। ततः उपसृत्य दन्तुरे तद्गुणाकृष्टोऽयं दिगंबरस्त्वमभिलिषति तं च अद्यापि नवनवतिवर्षदेशीया युवतिः तथा हि निबिडितनुनपूरा मधुरा कस्य निगूढा न सन्ति ते निधयः रिपुरिव यदि न विसर्पति करकिशलय बलयझङ्कारः तद् अनुष्ठीयतां युवयोर्विवाहः। तन्तुरा सलज्जम्। यदि युष्मकं सम्मतं भवति। सवासलिः सविमर्शं विषण्णं दिगंबरम् अवलोक्य युक्तमुक्तं व्यासेन बेपथुर्मलिनं वक्रं दिनादृग्गद्गदस्वरः मरणेयानि चिह्नानि तानि चिह्नानि याचके तद्विवाहाय समाहूयतां जङ्गमनामा चतुर्वेदः। ततः प्रविशति जङ्गमः। अद्य मम कुट्टनी विवाहाकृष्टस्य भुजाभ्यां गंगां समुतीर्य समागतस्य सन्ध्यापि विस्मृता आमन्त्रितस्यापि मे संध्या वंदन सक्तस्य महती बेलातिक्रांता तन्न युक्तं तथा चाह भगवान् व्यासः सकार्यव्यापृतेनापि धर्मः कार्यन्तरान्तरा दाम्ना बद्धोऽपि हि भ्राम्यन् घासग्रासं करोति गौः। ततः उपसरति क्षणपकः।
चतुर्वेद युष्मच्चरणयुगलं प्रणमामि। दोषाकर मुखी मेनाम दंतुराम प्राप्य चंडिका भजत्वं शूलिनः कांति श्मशानाश्रमवासिनः। भो भो चतुर्वेद सत्वरम अनुष्ठीयता मनयोर्विवाहः। ततः चतुर्वेदः साहसम् स्तनौ प्रचालितावस्य विमर्दाता विधौ मुखौ विशुष्कस्य नितंबस्य वार्तां कर्तुमिवद्यतौ तद अद्यैव ज्येष्ठा नक्षत्रे शनैः चराधिष्ठिते धनुषि लग्ने युक्तस्यादनयोर्विवाहः। तत्रैव वैधव्यं ध्रुवम् उपरितन भागे यदा वैधव्यं तदा को दोषः। साधु उक्तम्। चतुर्वेदः दिगंबरम् अर्कपुष्पैः अलङ्कृत्य तदुपसर्पतु तावदेनं वेषधारी करग्रहणाय दिगंबरः। ततः प्रविशति वरवेशधारी दिगंबरः। चतुर्वेदः स्वस्त्यनार्थं पुष्पाक्षतानि आदाय जातस्य हि ध्रुवं मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्यर्थे न त्वं शोचितुमर्हसि। दिगंबरः कुट्टनीं प्रति शनैः यूयं किं वेश्या माता उत वेश्या? यदि वेश्या तद्ग्रथनकं गृहाण, अथ यदि वेश्या माता तदभिवादये। अन्यस्मिन् समये भविष्यति। दिगंबरः करग्रहणं कृत्वा उपविशति। अस्मिन् कन्यादान समये दक्षिणार्थं सुगन्धताम्बूलार्थं च मया पदहडग्रामो दत्तः, मधुपर्कार्थं विषहडग्रामश्च। भो भो उपाध्याय यावदाभ्यां लीलागारे रतिर्न दीयते तावत् कुतो यौतुक कौतुकम्। एतयोः अत्र कौतुकागारे महाशय्या क्रियताम्, यो अत्र नीयते तस्य तत्रैव दाहो युक्तः। ततः चतुर्वेदः उभोऽपि अवलोक्य अपनीतः अस्य हट्यविलासिनि विमर्देन विगन्धः तदलं काल विलम्बेन प्रदीयतं मे वैवाहिकी दक्षिणा। दिगंबरः हरितकीयुगलम् उपनयति। ततः चतुर्वेदः सकोपम् अरे अरे निर्लज्ज नग्नक लुंचित केश दिगंबरः अनेक व्रत उपवास नियमपरस्य शूद्र प्रतिग्रहण निवृत्त्यस्य चतुर्वेद उपाध्यायिना शुक्लस्य महाब्राह्मणस्य मम दक्षिण प्रलोभस्तया कर्तव्यः तदेनमादाय आस्यामि। इति परस्परं दक्षिणकलाः कुलो नृत्यतः कुलव्याधिः परिवृत्य विहसत्कृतान्तनखच्छेदा अथवा तिमिराणाङ्घटानिविडा भगवत् समानं समुल्लसिता मिलिता यथा राक्षसराक्षसिकाः कनककङ्कणलम्भितबाहुलता घनकुन्तलका मुखभूषणकाः वर्षाः पुनर्मेघजलाकुलिता निबिडितपयोधरमण्डलिताः। इति पुनर्नृत्यतः चुम्बन्तः सरसी मुखं भुजवनं पान्थप्रमोदच्छिदः प्रोन्मीलन्नवमालिका परिमल श्रीखण्ड सम्बन्धिनः संभोगः समवैरिणः स्मरसर व्यापार विस्तारिणः कर्णाटी भुजवल्लिबन्ध विकला सर्पन्ति मन्दानिलाः। अपि च भूदेव स्वस्ति वादस्तिरयतु दुरितं निरुजः सन्तु सन्तः सन्तु पौढारि बिरबज विजयकलाशालिलक्षोनिपालाः आस्तं विद्वत् प्रकाण्ड श्रवण पुटचमत्कारिकाव्यं कवीनाम् अस्तु व्योम हसान्ति सृजतु हृदि मुदं निश्चलं चन्द्रचूडः। इति निष्क्रान्ताः सर्वे। दन्तुरा परिणयो नाम द्वितीयो अङ्कः। समाप्तमिदं लटकमेलकं नाम प्रहसनम्। छात्रेभ्यः धन्यवादाः। नूनं प्रहसनोपस्थानमिदं मनोविकासी आसीत् सर्वेषाम् इति सर्वेषां करताडने एव ज्ञायते। अत्रैव इदम् अनुष्ठानम् इदं सत्रं समाप्यते। तत्र शान्तिमन्त्रेण समाप्तिः क्रियते अस्य सत्रस्य। ॐ आप्यायन्तु ममाङ्गानि वाक् प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि
सर्वं ब्रह्म उपनिषदम् माहं ब्रह्म निराकुर्याम् मा ब्रह्म निराकरोत् अनिराकरणमस्त्वनिराकरणं मे अस्तु तदात्मनि निरते य उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ॐ शान्ति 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 हरि ओम तत्सत् श्रीरामकृष्णार्पणमस्तु। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्।